जयतु सुरभारती। रचयिता श्रीमन्मिथिला प्रसाद त्रिपाठी। भावमाला। नौम्यहं राघवं सानुजं सप्रेयं। ज्ञानिनामग्रगण्यो यतो वायुजो। राक्षसानाम भक्ष्याः कृता वानराः। पूजिताश्चापि लोके सुरैर्वन्दिताः। आदिपूजा कृता देववृद्धेरपे। क्षेमलाभो सुतौ यस्य जातौ गृहे। सिद्धियुक्ता मतिर्यस्य लक्ष्मीगृहे। तं भजे प्रार्थये श्रीगणेशं मुदा। यत्कृपातो भवेद्वाक्यमुकानने। नादतो वर्णशब्दादयो यत्कृताः। वागलङ्कारमप्यस्त्यजस्रं यतः। प्रार्थ्यते देवताभिः स्तुता भारती। गुरुभिव्यक्तये स्याद्य दीया कृपा। स्यान्मतिर्निर्मला चिन्तने यत्स्मृतौ। वन्दनादेव व्यासोऽपि पौराणिकः। अभूदधे तन्महो नौमि सारस्वतं। मातरं सन्दधे पितृदेवं भजे। आशिषा संस्कृते प्रेमजातं ययोः। संस्कृतायाञ्जलिः संस्कृतसृग्वणि। वृतपुष्पैरजस्त्रं प्रसादः अर्प्यते। विश्ववन्द्यापि भाषामृता या पुरा। साधुना जल्पकैः कथ्यते चेन्मृता। जन्मनो मृत्युपर्यन्तकं स्वीकृता। लोकसंस्कारवाणी कथं संस्कृता। संस्कृते ज्योतिषं शब्दशास्त्रादिकं। संस्कृते ज्योतिषं शब्दशास्त्रादिकं। संस्कृते विप्रवाणी तथा वेदगीह्ये। दर्शनान्याजगुः संस्कृते वैद्यकं। धर्मकामार्थमोक्षप्रदा आगमाः। संस्कृते सन्ति चेद्वेद्यते सद्बुधैः। तत्कथं भारतीयो नरीनृत्यते। संस्कृतं सन्त्यजन् भावदुःखो मुधा। भारतीसेवका भो बुधाः प्रार्थ्यते। संस्कृतोत्थानमद्यापि सञ्चिन्त्यताम्। ज्ञानभारं वहन्तः प्रमादः कथं। भारते संस्कृतज्योतिरादीप्यताम्। साम्प्रतं संस्कृतज्ञा अहोवर्जिताः। सन्ति सेवाविधौ शासनेनाप्यलं। वृत्तियाहित्यमद्यास्त्यतः केवलं। ज्ञानमाश्रित्य चैके रताः संस्कृते। भूरिसङ्ख्यैर्जनैर्भारते सर्वथा। दीनता वृत्तिहेतोर्दरी दृश्यते। चिन्तिता देवभाषारता निर्धनाः। सोदरं पूरणायापि दूनाः कलौ। प्राप्तवाणिज्यविज्ञानशिक्षा जनाः। लेख्यकर्मण्यथो सैन्यवृत्त्यां तथा। सन्ति मोदान्विताश्चेतदा संस्कृते। प्राप्तशिक्षाः कथं शासने नादृताः। मान्यता भारतीया च तचिन्तनं। वेशभूषास्मदीया वलिनामला। भोगिनः संस्कृतेरेव विध्वंसका। नित्यमेवास्ति तैः पालिता दासता। पण्डितो निन्द्यते द्राक्तरो वन्द्यते। मेहनादौ पशुत्वं वरीवृत्यते। चन्दनादिप्रलेपः शिखासूत्रके। सर्वमाडम्बरं गण्यते कोविदैः। सत्प्रणामः पदस्पर्शरीतिस्तथा। चाटुता निम्नता हीनता कथ्यते। तारवाण्या हलो हाय टाटा प्रियाः। सभ्यतायां वरिष्ठा मता भारते। सद्वरिष्ठः सुशिष्टः प्रणम्यो गुणी। सर्वविद्यासु निष्ठो विशिष्टो धनी। छन्दसां ग्राहकश्चेदलं विद्यया। चिन्तकाः शीलिनो यान्ति मोहं सदा। दर्शनार्थं यदा यान्ति वैदेशिकाः। वीक्ष्य काशीं कुरुक्षेत्रमेवं विधम्। औराश्चर्यतो रामजन्मोर्जिताम्। नैव वन्द्यास्त्ययोध्यापुरीयं हि सा। द्वारकावन्तिका कृष्णजन्मावनी। काञ्ची माया हरद्वारपुर्यस्तथा। मद्यामांसादिवृत्त्या तथा तस्करैः। दूषिताः धूम्रपानादिभिर्मोक्षदाः। तीर्थभूमौ च विद्यालये मन्दिरे। पाठपूजागृहे चोपदेशस्थले। शान्तिभङ्गप्रिया नीतिसेतुं सदा। लङ्घने पण्डिताः सन्त्यलं निर्भयाः। ब्रूहि सत्यं स्वधर्मचरत्वं सदा। नैव पाठ्यक्रमे शासकैः कल्पितं। नास्ति दोषो जनानामतः कथ्यते। भारते पीड्यते संस्कृतिः केवला। यत्र देशे तदीया क्षता संस्कृतिः। दम्भपूर्णाश्च ये नेतृवर्गास्तथा। सभ्यता सिन्धुपारेऽपि नालक्ष्यते। कुत्र राष्ट्रप्रमोदान्वितं जायते। मातृका जन्मभूः पितृदेवश्चखं। नैव जानन्ति तृष्णाकुलाः शासकाः। रक्षणायाशुतां संस्कृतिं भारते। संस्कृतिज्ञानमावश्यकं सर्वदा। क्वास्ति संस्कारभूर्देवभाषां विना। नैतिकार्धं कुतः संस्कृतं सन्त्यजन्। संस्कृते शीलरक्षोपदेशादिकं। जीवनार्थ सदा संस्कृतं भारते। जीवनान्ते च या नारकी यातना। कल्पितास्ते सदाचारसन्धारणे। संयमाः शास्त्रनिर्देशबोधस्त तथा। जीवने वृत्तिपावित्र्यहेतोः कृताः। याः कथाः बालबोधाय पूर्वं कृता। स्ताः पुराणेतिहासेषु मिथ्योदिताः। मन्यमानाः समालोचना तत्पराः। भारतीयास्तु मोहान्विताः विक्लवाः। रोगनाशाय या भारते पद्धतिः। हेतुनाशादृजोन्मूलिकासीत् पुरा। सापि विश्वसिताङ्ग्लप्रथापालकैः। अद्य वैद्या अलभ्या ध्रुवं ग्रामके। ग्रामवृक्षैश्च गेहस्थितैर्द्रव्यजै। यत्प्रयोगैश्च बभूयते रुक्षमः। नाद्य संलक्ष्यते शुचिवेदप्रियैः। द्राक्तरैरेव देशीविधिः खण्डितः। हास्यभावं गतोऽसौ च धन्वन्तरिः। सुश्रुतो वाग्भटो नापि संस्मर्यते। मौनभावं गताचारकी योजना। क्वाथकल्पोपचारा भृशं विस्मृताः। कैपशूलेन मार्टेन फोर्टेन वा। रोगशान्तिर्न पथ्यादिसङ्कल्पना। नासवारिष्टसेवा। रसाद्यास्तथा। भारते भारतीयो विधिर्विज्ञीतः। भारते सन्ति नाडीविदो दुर्लभाः। रोगिणां लक्षणान्येव दृष्टत्वायतो। नावलिहोनुपानं चिकित्साविधौ। पाल्यते टेबलेटोपचारे रतैः। वैद्यविद्याचनैरप्यहौ संस्कृतं। नैव संस्मर्यते प्रायशो वार्यते। तत्कथं संस्कृते सनिबद्धं पुरा। संहिताज्ञानमाप्त्यै च संकल्पना। आयुषो वेदविद्यासु ये स्नातका। नैव जानन्ति ते संस्कृतं सर्वथा। नास्त्यतः प्रीतिरल्पापि शास्त्रे स्वके।
कुञ्जिकाभ्यासतो द्राक्तराः सन्ति ते संस्कृतज्ञेन चेद्भावतः पठ्यते आयुषो वेदमद्यापि सद्वैद्यकः भूतले वन्दितः प्राणदाता सताम् भारतीयो विधिः स्यात् तथा रक्षितः रोगिचर्यां निदानं चिकित्साविधिं स्त्रीजनानां शिशूनां तथा रुक्षमं को निरुक्तं निघण्टुं च वेतुं भवेत् संस्कृतज्ञानहीनः समर्थोऽधुना संस्कृतज्ञानमाप्तुं च यावत् बुधाः नोत्सहन्ते न तावत् बुधा सन्ति ते वैद्य आत्मानमेते वृथा मन्वते शास्त्रबोधः कथं मूलबोधं विना भारतं कीदृशं पूर्वकाले भवद् कीदृशी संस्कृतिर्भारतीया पुरा जीवनं कीदृशं भारते भूनृणां वेतुमद्यापि जागर्त्यलं संस्कृतं संस्कृतिर्मानवीया तथा सभ्यता भाषणं मानवानां पुरा यादृशं प्राक्तनं भारतं ज्ञातुमिहा भवेद् चेदलं संस्कृतं सम्यगालोड्यताम् यापि लोके अस्ति रामायणी सत्कथा यादृशी संविदास्ते महाभारते अद्वितीया च पौराणिकी धारणा देवभाषां विनास्ते मुधा कल्पना कर्मतः क्षत्रियो अभुजनैर्वन्दितो रावणो ब्राह्मणो राक्षसत्वं गतः वानरा गृध्रभलूककाः कर्मभिः देवभावं गताः सन्ति रामायणे विग्रहो बन्धुषु स्वार्थबुद्धया स्त्रितो जिज्ञतुः सत्यधर्मो महाभारते संस्कृते वर्णिता कौरवाणां क्षति रक्षिकाचार्यवृत्तेः स्थिता संस्कृता दूतजं भूमेजं भ्रातृयुद्धं गृहे वर्णितं यच सर्वं महाभारते तत्र कृष्णेन गीतार्जुनायार्पिता ब्रह्मविद्यापि युद्धस्थले वर्णिता मोहनाशो बभावाशु लब्धा स्मृतिः विश्वरूपं तथा चार्जुनो दृष्टवान् भूतिमैश्वर्यमाप्तं जयञ्च श्रेयं यद्विना नैव तत्संस्कृतं संस्कृतं बाणभटः सुबन्धुः कवि संस्कृते गद्यबन्धे तु दण्डी कविर्विश्रुतः पद्यबन्धे च वाल्मीकिराद्यः कविः व्यासभासाश्वघोषादयः कीर्तिताः कालिदासो मयूरः कविर्भारविः शम्भुभूतिस्तथा भटनारायणः श्रीयुतो हर्षदेवोऽपि माघो बभूव देववाणिकविश्वग्रगण्या इमे व्यापृताः काव्यलालित्यवैशारदी रीत्यलङ्कारवृत्तिस्तथा च ध्वनिः निर्मलौचित्यवक्रोक्तिवृत्तिरसो यत्र चोक्ताः कवीन्द्रा इमे संस्कृते पद्यमेकाक्षरं द्वयक्षरं बन्धजं विश्वभाषासु लुप्ता विना संस्कृतं काव्यशिक्षा कला संस्कृते विद्यते गौरवं तन्मदीयं स्थितं संस्कृते नास्ति काव्यात्मचिन्तान्यभाषास्वयं वर्णमात्रादिभिर्वृत्तिशिक्षा तथा भावसापेक्षवर्णैः रसाः संस्कृते केवलं वर्णिताः सन्ति काव्यादिषु नात्मबोधं विना भारते चिन्तनं नात्मबोधादृते शान्तिसङ्कल्पना नात्मबोधादृते मोक्षलाभस्तथा सर्वमेतद्विना संस्कृतं दुर्लभं वेदपाठस्य याविष्कृता पद्धतिः पूर्वकालेऽधुना ह्रसतां सा गता नैव माला शिखा दण्डरेखा जटा पाठका न ध्वजस्यापि लोके स्थिताः नैव विज्ञारथस्यापि विप्राः क्वचिद् दुर्लभास्ते घनस्यापि सा पद्धतिः या द्वितीया विद्या वैदिकैरक्षिता नाच सा रक्षणीया बुधैर्यत्नतः वेदमन्त्रैर्मुखे वह्निमन्थक्रिया यज्ञतो वृष्टिरारोग्यलाभस्तथा पुत्रयागादिसङ्कल्पना कल्पना साम्प्रतं नैव विज्ञा अतस्तन्मृषा यादृशं सामगानं पुरावर्तितं हस्तकण्ठस्वराणां विधिश्चादृतः विस्वरिणेन्द्रशत्रुर्मुतो यादृशः तादृशं विस्मृतं सर्वमस्मद्विधैः यादृशी संस्थितिर्खे ग्रहाणां गतिः जातमासीत् पुरा ज्योतिषां वेत्रेभिः नाद्य तद्गण्यते अतो मुधा मन्यते ज्योतिषां शास्त्रमद्यास्ति लोपं गतं योगविद्याश्रिता खेचरी प्रक्रिया भारते योगिभिर्जीवितासीत् पुरा अमृतत्वं च दीर्घायुरादीयते यतया नाद्य सर्वं विना संस्कृतं वर्णकोशस्तथा शब्दकोशो यथा संस्कृतेनेकशोर्थान्वितः प्राप्यते अन्यभाषासु सूर्याय चन्द्राय नो नैकशब्दाः लभन्ते विना संस्कृतं यास्ति वैदेशिकानां प्रिया भाषणे तत्र कर्णे कटुः संरवो जायते शब्दशास्त्रं न तस्यास्तु सम्प्राप्यते शंसनं दासतायाः परं भारते बेनिसन् ग्रीफिथो मोक्षमूलस्तथा संस्कृतज्ञाश्च तीबो गफश्चाभवन् चेत्कथं भारतीयैर्न पापठ्यते हन्त भाषा स्वकीया स्वदेशे मृता कीथमुग्धानलौ वेण्टरोनित्सकः गायगर बेबरो डेविडश्च स्मिथो रायसश्चैव गेटेस्तथा विश्रुताः संस्कृतार्थाः कथं नैव ये मामकाः मातृभाषाङ्ग्लभाष्येव येषां पुरा तैरपीयं प्रभावादलं शिक्षिता मन्यमाना जनाः पण्डितं भारते भाषणे लेखने संस्कृता निर्गताः चेद्वयं भारतीयाः प्रयासे रताः स्यामवश्यं प्रयोगे ध्रुवं संस्कृता आगमिष्यत्यजस्रं जनैर्वन्दिता विश्वभाषापि भव्या भवित्री तदा भारते चोत्तरे ये जनाः प्रायशो राष्ट्रभाषां च हिन्दीं वरं मन्वते दक्षिणस्थाः सदा भाषणायोद्यताः आङ्ग्लभाषां न हिन्दीं प्रियां प्रीणते राष्ट्रभाषाविवादो वरीवृत्यते तस्य शान्त्यै प्रयासो अपि चेत् भारते स्वीकृतिः संस्कृतार्थं भविष्यत्यलं भारतीयरैरभीष्टं यतः संस्कृतं कन्नडस्तेलुगुर्वा मराठी गिरा तामिळी चैव मलयालमी गुर्जरी बङ्गवाणी निमाडी व्रजीवावधी सिन्ध पञ्जाब राजस्थले भाषिताः मालवी कौरवी भोजपुर्यां भवोरो हरियाणवी या अपि छत्तीसपूर्वे भाषिता स्यात् बघेली बुन्देली विभाषा प्रेया भारतीयासु च क्षेत्रभाषास्वलं
संस्कृतस्यैव शब्दाः लभन्ते मुहुः चेद्विभाषादिबोधाय सद्भावना नैव पूर्णा भवेत् देवभाषां विना। संस्कृतं भारते लोकभाषा पुरा राजभाषा बभूवेयमाद्या तथा संस्कृतात् पालिभाषा तथा प्राकृता वागभुवनपभ्रंशभाषा शुभा शौरसेनी व्रजे मागधी मागधे कौशले चार्धपूर्वा मता मागधी सिन्धुदेशे अथ पैशाचिकी भारती भाषिता आसीद् विदर्भ महाराष्ट्र्यया भारतीयासु भाषासु पारंगतो भूयते संस्कृतज्ञानिना सर्वथा वेत्रेभिः सर्वदा संस्कृतं वन्द्यते पठ्यते रक्ष्यते पूज्यते प्रार्थ्यते संस्कृतिं भारतीयां व्रता रक्षितुं जातिधर्मान्वितञ्चैक्यमालोक्यते सर्वभूतेषु सौख्यं दरीधर्तेया सर्वतः सा अस्ति भाषा प्रिया संस्कृता। भारते भाषणं संस्कृते सर्वतः स्याद्यथा मातृभाषापदे संस्कृता देववाणी भवेद्राष्ट्रभाषा यथा चिन्तयन्त्वेव लोके बुधाः पण्डिताः सन्ति सिंहा वने नैकसंख्यान्विता नैव लोके मयूरास्तथा भूरिशः सर्वतः नैव वृक्षा वटस्यास्त्रिता राष्ट्रिया सन्ति सर्वेऽल्पसंख्यान्विताः चेतथा संस्कृतं भाषमाणा जना नैव देशेऽप्यनेके लभन्ते यदा राष्ट्रभाषा भवेनो कथं संस्कृतं लोकभाषासु शब्दा अनेके यतः पालिताः कीरमार्जारश्वानस्तथा पालयन्त्याङ्ग्लभाषानिदेशं गृहे संस्कृताङ्ग्यां कथं ते धरिष्यन्ते नो नैव विद्मो वयं दूषणं तेषु बालभावात् प्रयोगान्वितां भारतीं मातुरुक्तां पितुः प्रेरितां स्वे गृहे भाष्यमाणां विभाषां सदा बालकाः आलपन्तीह लोके तथा संस्कृतं भाष्यमाणा जनैः भाषिता सा भवेद् भाष्यते येन सा भाषिता स्यात् कथं स्यात् समृद्धा जनैरादृता भाषिता लोकभाषा भवेत्री ध्रुवं भारते प्रातरुत्थानतः स्वस्थतायै सदा रात्रिकाले शयानं परिव्याप्य धर्मशास्त्रोदिता सैव दैनन्दिनी संस्कृतिवर्णिचर्यापि वैज्ञानिकी देह आद्यस्ततो धर्मसंसाधनं कल्पयित्वा सदाचारशिक्षोदिता जीवनान्ते मृतिर्नैव मोक्षान्विता ब्रह्मसायुज्य संकल्पना संस्कृते विश्वमध्ये स्वदेशस्य भाषा प्रिया भारते हन्त नैतादृशी धारणा भारतीयासु भाषासु याद्या पुरा नैव संस्मर्यते त्यज्यते सा गिरा भारते पूर्वजानां गिरा का प्रिया हिन्दुसंस्कार भाषास्ते का भूतले मंत्रभाषा च का तंत्रभाषा तथा संस्कृता देवभाषा बुधानां प्रिया मुस्लिमा सन्ति चोर्द्विप्रिया जन्मत शाङ्ग्लभाषा प्रिया सन्ति चेशानुगाः हिन्दवो नैव जाने कथं संस्कृतं विस्मरन्तोऽन्यभाषासु मोहान्विताः सर्वदान्ये स्वभाषा प्रवृद्धधैरताः सन्ति देहेन चार्थेन चितेन च नैव जाने कथं भारतीयैरहो पूर्वजानां प्रियं संस्कृतं त्यज्यते आम् पराधीनता कारणं चेतदा साम्प्रतं भारते वै निजाधीनता भारतीयैर्विदेशे प्रथा नन्द्यते का कथा संस्कृतं रक्षितुं भूतले अन्तहीना कलौ भौतिकी प्रोन्नतिः नास्ति शान्तिस्तथा तोषलाभोप्यतः भक्तियोगात्मबोधार्थमारोग्यदा भारतीया विधा संस्कृते रक्षिता यस्य भाषा परार्थं परं भूषणं भावभूमिः परा वेशभूषा परा सभ्यतां यः पर्यशां बिभर्ति अद्य चेद् नौ स्वतन्त्रः सदेशे स्वतन्त्रे अपि स्वे यावदासीत् पराधीनता भारते संस्कृतोन्मूलनार्थं सदा तत्पराः संस्कृतिज्ञा बभूवुर्हि वैदेशिकाः जीविताद्यापि तैर्हि सितेयं वृषं खण्डिता भूरिशश्चैव वैदेशिकैः अद्य शिष्टा वराकी विशिष्टा शुभा संस्कृतिर्भारतीया स्थिता यादृशी रक्षिताभूत् पुरा संस्कृतेनैव सा भारते तत्सुरक्षा न सम्पत्स्यते चेदवश्यं विनष्टा भवित्रिह सा रक्षिता संस्कृतद्वेषिभिर्या पुरा सा स्वतन्त्रे अपि देशे मुमुक्षान्विता संस्कृतिरेव नाशाजना भारते मानसं पारतन्त्र्यं च वक्ष्यन्ति चेत् तद्ध्रुवं राष्ट्रनाशस्य सम्भावना नाशितं चिन्तयित्वा च तैः संस्कृतं यादृगप्यस्ति सर्वैः सदोपेक्षित तादृशञ्चास्य रूपं न चिच्छिष्यते तत्प्रचाराय देशे स्वतन्त्रेऽपि तत् पारतन्त्र्यग्रसिष्णुर्विना संस्कृतं दास्यभावे स्वदेशे अपि वैदेशिकैः संस्कृतिः संस्कृतञ्चापि नश्येद्यथा योजनाबद्ध एव प्रयासस्तथा तैरलं कारितस्तद्वयं वञ्चिताः दीनतां प्रापिता पण्डितैर्वञ्चिता शोषिता संस्कृतज्ञैर्गिरा भारती हन्त लाभाय स्वार्थे रतैर्प्रियैः भाषणे नादृता वञ्चने स्वीकृता वावदुकां मुधा स्वार्थपूर्त्यै रताः नास्य संरक्षणे तत्परा यत्नतः संस्कृतज्ञाः स्वगेहे सदा संस्कृतं सन्त्यजन्तोऽपि मोदान्विता भारते संस्कृता निर्गता लोकभाषा भृशं वन्दिताश्चादृताः सन्ते भाषास्तथा नैव संस्मर्यते मातृभावं गता चापहा मामकैर्जन्मदोत्सर्जिता स्वोदरं पूर्णायास्ते भाषा प्रिया भाषणे स्याः प्रचारे प्रसारे वयं नैव युक्ता अतो विश्ववन्द्यापि गीह्ये मृत्युभावं गता चामृता संस्कृता भो बुधाः पण्डिताश्चापि पौराणिकाः भारते संस्कृतोत्थानहेतोः शुभः एष कालोऽस्ति सजीभवन्त्वात्मनां संस्कृतिं पान्तु सम्प्रार्थयामो वयं कर्मकाण्डेषु संस्कारविद्यादिषु ज्योतिषां कर्मणीत्थं कथावाचने पाठकार्ये रताः पण्डिताः पूजने नैव ते संस्कृतं शिक्षितुं चोद्यताः संस्कृतेनैव येषां प्रतिष्ठाधुना
नास्ति वृत्तिस्तु येषां विना संस्कृतं संस्कृतेनैव यथार्जने पंडिताः हन्त तैरेव विस्मर्यते संस्कृतं भारतीयैः किशोरैः क्षणं धार्यताम् भारतीरक्षणं सव्रतं कल्प्यताम् भारते राष्ट्रभाषा यथा वेदगीह्ये जायतां तादृशं तद्व्रतं पाल्यताम् प्रत्ययादेव लोके जनाः संस्कृताः प्रत्ययेभ्यः पदत्वं सदा संस्कृते कोऽपि शब्दो विना प्रत्ययं स्यानके संस्कृते प्रत्ययो भारतस्यास्त्वतः जीवनोद्धारकृत्साधनं किं सखे संस्कृते रक्षणार्थं कृती कः कलौ कश्च लालित्यमाधुर्यपुराश्रितः संस्कृतं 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 केवलं केन देवाश्च सम्भाषणे हर्षिताः कास्ति शिलादिशिक्षारता भारती लोकवन्द्या पुरासीत् सुधाक्तापेका संस्कृतेनैव सा संस्कृता संस्कृता यैव भाषासु मुख्या पुरा भारते भारती वाक्च दिव्या सुराणां प्रिया रीत्यलङ्कारझङ्कारनादाकुलां सेवतां ताम्रसेनान्वितां संस्कृतां भारते भारती संस्कृतिराजतां भारतं भासि लीनं सदा जायतां भातु विश्वे विभा मोक्षदा साम्प्रतं भारते भातु भव्यामृता भारती मातृदेवो अर्चितः पितृदेवस्तथा स्यात् गुरुर्वन्दितो मोदपूर्णो गृही स्याच सत्यप्रियः सत्यनिष्ठस्तथा शिष्यवर्गः सदा शासितः स्यात् बुधैः मा अस्तु बालो अपि फल्मप्रियो भारते चा अस्तु संस्कारितः शीलवृत्त्यादिभिः सा अस्तु लक्ष्मीगृहे पाणिसंस्कारतो मा अस्तु स्वच्छन्दचारी गृही भारते बालकाः संस्कृताध्यायिनो भारते व्रतः संस्कृते जायताम् भारतीयैरजस्त्र तथा यत्नतः तत्प्रयासो विधेयोऽस्य संरक्षणे भारतं चास्मदीयं सुदेशं प्रियं संस्कृतिर्भारतीयानवद्या प्रिया भारतीयोऽस्ति धर्मो मदीयो मलो भारतीयास्तु भाषा ततः संस्कृता पद्यपुष्पैरियं गुम्फिता रागतः संस्कृतज्योतिषे स्रग्विणी भावतः भावमाला बुधोरः स्थले राजताम् भारते भातु सा संस्कृता भारती शम्भुनेत्राष्टरात्रेकवर्षे कृता मासि चान्ते प्रसादेन या निर्मिता संस्कृतज्योतिषे भावमाला शुभा भार्गवेन त्रिपाठीभवेनार्प्यते सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चिदुःखभाग् भवेत्।